श्रीमन्मातरम् अम्बिकाम् विधिमनोजाताम् सदाभीष्टदाम् स्कन्देष्टाम् च जगत्प्रसूम् विजयादाम् सत्पुत्रसौभाग्यदाम् सद्रत्नाभरणान्विताम् सकरुणाम् शुभ्राम् शुभाम् सुप्रभाम् षष्टांशाम् प्रकृतेः परम् भगवतीम् श्रीदेवसेनाम् भजे। षष्टांशाम् प्रकृतेः शुद्धाम् सुप्रतिष्ठाम् च सुव्रताम् सुपुत्रदाम् च शुभदाम् दयारूपाम् जगत्प्रसूम् श्वेतचम्पकवर्णाभाम् रक्तभूषणभूषिताम् पवित्ररूपाम् परमम् देवसेनाम् पराम् भजे। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठ्यै देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठ्यै देव्यै नमो नमः। सृष्टिषष्टांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। सारायै शारदायैका परादेव्यै नमो नमः। बालादिष्टातृदेव्यै षष्ठीदेव्यै नमो नमः। कल्याणदेव्यै कल्याण्यै फलदायै च कर्माणाम् प्रत्यक्षायै सर्वभक्तानाम् षष्ठ्यै देव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपयै वन्दितायै नृणां सदा हिंसाक्रोधवर्धितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियं देहि पुत्रं देहि सुरेश्वरी मानं देहि जयं देहि द्विषो जहि महेश्वरी। धर्मं देहि यशो देहि षष्ठीदेवी नमो नमः। देहि भूमिं प्रजं देहि विद्यां देहि सुपूजिते कल्याणं च जयं देहि विद्यादेवी नमो नमः। फलश्रुति इति देवीं च संस्तुत्य लभे पुत्रं प्रियव्रतं यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादाता। षष्ठीस्तोत्रमिदं ब्रह्मान्यः शृणोति वत्सरम् अपुत्रो लभते पुत्रं वरं सुचिरजीवनं वर्षमेकं च यभक्त्या संस्तुत्येदं शृणोति च। सर्वपापविनिर्मुक्ता महावन्ध्या प्रसूयते वीरं पुत्रं च गुणिनं विद्यावन्तं यशस्विनं सुचिरायुष्यवन्तं च सुते देवि प्रसादतः। काकवन्ध्या च या नारी मृतपत्या च भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति चेत् मासे न मुच्यते रोगान् षष्ठीदेवी प्रसादतः। जय देवी जगन्मातः जगदानन्दकारिणी प्रसीद मम कल्याणी। नमस्ते षष्ठीदेवते श्रीषष्ठीदेवी स्तोत्रं सम्पूर्णम्।